जय जय जनयित्री कल्याण संधात्री गान्धर्व विद्या कलाकण्ठनालां त्रिवेदीवळीं सार साहित्य सौहित्य निर्विर्तित प्रोल्लसदृक्तरङ्गां मनेकाभिचार क्रिया होम धूमावळी मे च काधर्वणाम्नाय रोमावळीं कल्पशिक्षाक्षरा कल्पसाक्षाच्चरित्रां निरुक्तप्रियोक्तिं भुजद्वन्द्वतामश्नुवासेन संशोभितां छन्दसा जातिवृत्तप्रभेदप्रभिन्नेन विद्यामयीं त्वां भजे। भगवती गुणदीर्घभावोद्भवां सन्ततिं तन्दधानां महाशब्दनिष्पादकव्याक्रियाशास्त्र काञ्चीकलापं कटिमण्डले भभृतिं ज्योतिषाहारदण्डेन तारोदयस्फूर्ति विद्योतमानेन विभ्राजिताम् आत्मपक्षानुरागान्विताभ्यां भाभ्यां च पूर्वोत्तराभ्यां महादर्शनाभ्यां प्रतिष्ठापितोष्टप्रवाळां परब्रह्मकर्मार्धवेदप्रभेदाद्विदाय त्वदाद्वीं शरीरां प्रतिष्ठां परां प्राप्तया चारुमीमांसया मांसलेनोरुयुग्मेन सम्यक् पराच्छादनं लालयन्तीं मुहुपत्रदाने गुणान्वितपूग सकृत्खण्डनं प्रौढिमाढौकमानेन दन्तात्मना तर्कशास्त्रेण कामाप्यभिख्यां मुखे ख्यापयन्तीं ध्रुवं देवी वन्दे तमां त्वामहं द्रुहिणी गृहिणी मत्स्यपद्मादिसंलक्षितं पाणिपद्मं त्वदीयं पुराणं शिरस्तावकं निर्मलं धर्मशास्त्रं दलाभ्यां भ्रुवावों क्रिया मन्त्रराजस्य त्वद्बिन्दुना चित्रकं पालभागे तदर्धेन्दुना ते विरिञ्चीर्विपञ्चीकलक्वाणचापं प्रणीन्ये स्वयं भवतु मम सदा शुभं भारती। त्वत्प्रसादादसाधारणा तत्कृपाधारभूतं प्रभूतं नमः सोमसिद्धान्तकान्ताननायै नमस्तून्यवादात्ममध्यान्वितायै सुविज्ञानसामस्य हृत्पङ्कजायै नमस्तेस्तु साकारता सिद्धिभूम्ने नमस्तेस्तु कैवल्यकल्याणसीम्ने नमः सर्वगीर्वाणि चूडामणिस्त्रेणि शोणप्रभाजालबालतपास्मेरपादाम्बुजायै नमस्ते शरण्ये नमस्ते वरण्ये नमः शर्मदायै नमो नर्मदायै नमो शाश्वतायै नमो विश्रुतायै नमः शारदायै नमस्ते नमः। श्रीनाथकवि शृङ्गारनैषधं भारती दण्डकं श्रीसरस्वती दण्डकं समाप्तम्। जय जय जनयित्री कल्याण संधात्री गान्धर्व विद्या कलाकण्ठनालां त्रिवेदीवळीं सार साहित्य सौहित्य निर्विर्तित प्रोल्लसदृक्तरङ्गां मनेकाभिचार क्रिया होम धूमावळी मे च काधर्वणाम्नाय रोमावळीं कल्पशिक्षाक्षरा कल्पसाक्षाच्चरित्रां निरुक्तप्रियोक्तिं भुजद्वन्द्वतामश्नुवासेन संशोभितां। छन्दसा जातिवृत्तप्रभेदप्रभिन्नेन विद्यामयीं त्वां भजे। भगवती गुणदीर्घभावोद्भवां सन्ततिं तन्दधानां महाशब्दनिष्पादकव्याक्रियाशास्त्र काञ्चीकलापं कटिमण्डले भभृतिं ज्योतिषाहारदण्डेन तारोदयस्फूर्ति विद्योतमानेन विभ्राजिताम् आत्मपक्षानुरागान्विताभ्यां भाभ्यां च पूर्वोत्तराभ्यां महादर्शनाभ्यां प्रतिष्ठापितोष्टप्रवाळां परब्रह्मकर्मार्धवेदप्रभेदाद्विदाय त्वदाद्वीं शरीरां प्रतिष्ठां परां प्राप्तया चारुमीमांसया मांसलेनोरुयुग्मेन सम्यक् पराच्छादनं लालयन्तीं मुहुपत्रदाने गुणान्वितपूग सकृत्खण्डनं प्रौढिमाढौकमानेन दन्तात्मना तर्कशास्त्रेण कामाप्यभिख्यां मुखे ख्यापयन्तीं ध्रुवं देवी वन्दे तमां त्वामहं। द्रुहिणी गृहिणी मत्स्यपद्मादिसंलक्षितं पाणिपद्मं त्वदीयं पुराणं शिरस्तावकं निर्मलं धर्मशास्त्रं दलाभ्यां भ्रुवावों क्रिया मन्त्रराजस्य त्वद्बिन्दुना चित्रकं पालभागे तदर्धेन्दुना ते विरिञ्चीर्विपञ्चीकलक्ष्माणचापं प्रणीन्ये स्वयं भवतु मम सदा शुभं भारती। त्वत्प्रसादादसाधारणा तत्कृपाधारभूतं प्रभूतं नमः सोमसिद्धान्तकान्ताननायै नमस्तून्यवादात्ममध्यान्वितायै सुविज्ञानसामस्य हृत्पङ्कजायै नमस्तेस्तु साकारता सिद्धिभूम्ने नमस्तेस्तु कैवल्यकल्याणसीम्ने नमः सर्वगीर्वाणि चूडामणिस्त्रेणि शोणप्रभाजालबालतपास्मेरपादाम्बुजायै नमस्ते शरण्ये नमस्ते वरण्ये नमः शर्मदायै नमो नर्मदायै नमो शाश्वतायै नमो विश्रुतायै नमः शारदायै नमस्ते नमः। श्रीनाथकवि शृङ्गारनैषधं भारती दण्डकं श्रीसरस्वती दण्डकं समाप्तम्। जय जय जनयित्री कल्याण संधात्री गान्धर्व विद्या कलाकण्ठनाळां त्रिवेदीवळीं सार साहित्य सौहित्य निर्विर्तित प्रोल्लसदृक्तरङ्गां मनेकाभिचार क्रिया होम धूमावळी मेचकाधर्वणां नाय रोमावळीं कल्पशिक्षाक्षरा कल्पसाक्षाच्चरित्रां निरुक्तप्रियोक्तिं भुजद्वन्द्वतामश्नुवासेन संशोभितां छन्दसा जातिवृत्तप्रभेदप्रभिन्नेन विद्यामयीं त्वां भजे। भगवती गुणदीर्घभावोद्भवां सन्ततिं तन्दधानां महाशब्दनिष्पादकव्याक्रियाशास्त्र काञ्चीकलापं कटिमण्डले भभृतिं ज्योतिषाहारदण्डेन तारोदयस्फूर्ति विद्योतमानेन विभ्राजिताम् आत्मपक्षानुरागान्विताभ्यां भाभ्यां च पूर्वोत्तराभ्यां महादर्शनाभ्यां प्रतिष्ठापितोष्टप्रवाळां परब्रह्मकर्मार्धवेदप्रभेदाद्विदाय त्वदाद्वीं शरीरां प्रतिष्ठां परां प्राप्तया चारुमीमांसया मांसलेनोरुयुग्मेन सम्यक् पराच्छादनं लालयन्तीं मुहुपत्रदाने गुणान्वितपूग तकृत्खण्डनं प्रौढिमाढौकमानेन दन्तात्मना तर्कशास्त्रेण कामाप्यभिख्यां मुखे ख्यापयन्तीं ध्रुवं देवी वन्दे तमां त्वामहं। द्रुहिणी गृहिणी मत्स्यपद्मादिसंलक्षितं पाणिपद्मं त्वदीयं पुराणं चिरस्तावकं निर्मलं धर्मशास्त्रं दलाभ्यां भ्रुवावों क्रिया मन्त्रराजस्य त्वद्बिन्दुना चित्रकं पालभागे तदर्धेन्दुना ते विरिञ्चीर्विपञ्चीकलक्ष्माणचापं प्रणीन्ये स्वयं भवतु मम सदा शुभं भारती। त्वत्प्रसादादसाधारणा तत्कृपाधारभूतं प्रभूतं नमः सोमसिद्धान्तकान्ताननायै नमस्तून्यवादात्ममध्यान्वितायै सुविज्ञानसामस्य हृत्पङ्कजायै नमस्तेस्तु साकारता सिद्धिभूम्ने नमस्तेस्तु कैवल्यकल्याणसीम्ने नमः सर्वगीर्वाणि चूडामणिस्त्रेणि शोणप्रभाजालबालतपास्मेरपादाम्बुजायै नमस्ते शरण्ये नमस्ते वरण्ये नमः शर्मदायै नमो नर्मदायै नमो शाश्वतायै नमो विश्रुतायै नमः शारदायै नमस्ते नमः। श्रीनाथकवि शृङ्गारनैषधं भारती दण्डकं श्रीसरस्वती दण्डकं समाप्तम्।